66th shloka. Words first. Creedartham. Creedartham. Srijasi. Srijasi. Prapancham. Prapancham. Akhilam. Akhilam. Creedamrugaste. Creedamrugaste. Janaha. Janaha. Full line. Creedartham srijasi prapancham akhilam, Creedamrugaste janaha. क्रीडार्थं सृजसि प्रपञ्चम् अखिलं क्रीडामृगास्ते जनाः यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत् फुल लाइन यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत् यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणं मच्चेष्टितं निश्चितं फुल लाइन शम्भो स्वस्य कुतूहलस्य करणं मच्चेष्टितं निश्चितं शम्भो स्वस्य कुतूहलस्य करणं मच्चेष्टितं निश्चितं तस्मान्मामक रक्षणं पशुपते कर्तव्यमेव त्वया फुल लाइन तस्मान्मामक रक्षणं पशुपते कर्तव्यमेव त्वया तस्मान्मामक रक्षणं पशुपते कर्तव्यमेव त्वया क्रीडार्थं सृजसि प्रपञ्चम् अखिलम् क्रीडार्थं सृजसि प्रपञ्चम् अखिलम् क्रीडामृगास्ते जनाः यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणं मच्चेष्टितं निश्चितं तस्मान्मामक रक्षणं पशुपते कर्तव्यमेव त्वया फुल श्लोका क्रीडार्थं सृजसि प्रपञ्चम् अखिलं क्रीडामृगास्ते जनाः यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणं मच्चेष्टितं निश्चितं तस्मान्मामक रक्षणं पशुपते कर्तव्यमेव त्वया 67th shloka. Words first. बहुविध परितोष बाष्प पूर we will join बहुविध परितोष बाष्पपूर स्फुट पुलकांकित चारु भोग भूमिं स्फुट पुलकांकित चारु भोग भूमिं we have to join both the lines बहुविध परितोष बाष्पपूर स्फुट पुलकांकित चारु भोग भूमिं
बहुविधपरितोषबाष्पपूरस्फुटपुलकाङ्कितचारुभोगभूमिम् चिरपद फलकाङ्क्षि फलकाङ्क्षि सेव्यमानाम् फुल लाइन चिरपद फलकाङ्क्षि सेव्यमानाम् चिरपदफलकाङ्क्षि सेव्यमानाम् परम सदाशिव भावनाम् we will join परम सदाशिव भावनाम् प्रपद्ये which tune बहुविध परितोष बाष्पपूरस्फुटपुलकाङ्कित चारुभोगभूमिम् बहुविधपरितोषबाष्पपूरस्फुटपुलकाङ्कितचारुभोगभूमिम् चिरपदफलकाङ्क्षि सेव्यमानाम् परमसदाशिव भावनाम् प्रपद्ये फुल श्लोक बहुविध परितोष बाष्पपूरस्फुटपुलकाङ्कित चारुभोगभूमिम् चिरपदफलकाङ्क्षि सेव्यमानाम् परमसदाशिव भावनाम् प्रपद्ये 68th श्लोक अमित मुदमृतम् मुहुर्दुहन्तीम् फुल लाइन अमितमुदमृतम् मुहुर्दुहन्तीम् विमल भवत्पद गोष्ठम् आवसन्तीम् फुल लाइन विमल भवत्पद गोष्ठम् आवसन्तीम् सदय पशुपते सुपुण्यपाकाम् फुल लाइन सदय पशुपते सुपुण्यपाकाम् मम परिपालय भक्तिधेनुम् एकाम् फुल लाइन मम परिपालय भक्तिधेनुम् एकाम् which tune अमितमुदमृतम् मुहुर्दुहन्तीम् विमल भवत्पद गोष्ठम् आवसन्तीम् सदय पशुपते सुपुण्यपाकाम् मम परिपालय भक्तिधेनुम् एकाम् फुल श्लोक अमितमुदमृतम् मुहुर्दुहन्तीम् विमल भवत्पद गोष्ठम् आवसन्तीम् सदय पशुपते सुपुण्यपाकाम् मम परिपालय भक्तिधेनुम् एकाम् 69th श्लोक जडता पशुता कलंकिता फुल लाइन जडता पशुता कलंकिता कुटिलचरत्वं च नास्ति मयि देव कुटिलचरत्वं च नास्ति मयि देव अस्ति यदि राजमौले
अस्ति यदि राजमौले अस्ति यदि राजमौले भवदाभरणस्य भवदाभरणस्य नास्मि नास्मि किं किं पात्रम् पात्रम् फुल् लैन् भवदाभरणस्य नास्मि किं पात्रम् भवदाभरणस्य नास्मि किं पात्रम् वित् ट्यून् जडता पशुता कलङ्किता जडता पशुता कलङ्किता कुटिलचरत्वं च नास्ति मयि देव कुटिलचरत्वं च नास्ति मयि देव अस्ति यदि राजमौले अस्ति यदि राजमौले भवदाभरणस्य नास्मि किं पात्रम् भवदाभरणस्य नास्मि किं पात्रम् फुल् श्लोक जडता पशुता कलङ्किता कुटिलचरत्वं च नास्ति मयि देव अस्ति यदि राजमौले भवदाभरणस्य नास्मि किं पात्रम् 70th श्लोक अरहसि अरहसि रहसि रहसि स्वतन्त्रबुद्ध्या स्वतन्त्रबुद्ध्या फुल् लैन् अरहसि रहसि स्वतन्त्रबुद्ध्या अरहसि रहसि स्वतन्त्रबुद्ध्या परिवसितुं परिवसितुं सुलभः सुलभः प्रसन्नमूर्तिः प्रसन्नमूर्तिः फुल् लैन् परिवसितुं सुलभः प्रसन्नमूर्तिः परिवसितुं सुलभः प्रसन्नमूर्तिः अगणित अगणित फलदायकः फलदायकः अगणित फलदायकः अगणित फलदायकः प्रभुर्मे प्रभुर्मे फुल् लैन् अगणित फलदायकः प्रभुर्मे अगणित फलदायकः प्रभुर्मे जगदधिको जगदधिको हृदि हृदि राजशेखरोऽस्ति राजशेखरोऽस्ति फुल् लैन् जगदधिको हृदि राजशेखरोऽस्ति जगदधिको हृदि राजशेखरोऽस्ति वित् ट्यून् अरहसि रहसि स्वतन्त्रबुद्ध्या अरहसि रहसि स्वतन्त्रबुद्ध्या परिवसितुं सुलभः प्रसन्नमूर्तिः परिवसितुं सुलभः प्रसन्नमूर्तिः अगणितफलदायकः प्रभुर्मे अगणितफलदायकः प्रभुर्मे जगदधिको हृदि राजशेखरोऽस्ति जगदधिको हृदि राजशेखरोऽस्ति फुल् श्लोक अरहसि रहसि स्वतन्त्रबुद्ध्या परिवसितुं सुलभः प्रसन्नमूर्तिः अगणितफलदायकः प्रभुर्मे जगदधिको हृदि राजशेखरोऽस्ति